सरस्वती देवी भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी स्वर्लोक परमा षष्टिर्मातृका जीवरूपिणी नित्या सर्वगतानन्ता नित्यानन्दा निरञ्जना नित्य प्रकाशिनी देवी स्वप्रकाश त्रिपुरा भैरवी विद्या हंसा वागेश्वरी शिवा वामात्रा च कालरात्रि त्रिलोचना महाकाली सा महागौरी तिलोत्तमा काली करालि विक्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपा चा चामुण्डा चा, लिङ्गधारिणी त्रैलोक्य विजया देवी त्रैलोक्य विजयोत्तमा सिद्धलक्ष्मीर् महालक्ष्मीर् मोक्ष मार्ग प्रदायिनी उमा भगवती दुर्गा चण्डी दाक्षायणी परा धरा वेला लोकमाता हरिप्रिया पार्वती च रमा देवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विद्रुपानन्तरूपिणी पञ्चभूतात्मिका वाणी पञ्चैका पञ्चरूपिणी षष्टिता पूजिका पडितरमुक्ति भुक्ति गायत्री साङ्ख्य सावित्री प्रणवामृता देवमाता सुदेशानि वेद धर्मात्मिका कृतिः सङ्ख्या जाति क्रिया यश विद्या महाविद्या गुह्य विद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा फलप्रदा देवी हृदय ग्रन्थि भेदिनी सहस्रादित्य सङ्काशा चन्द्रिका चन्द्र रूपिणी अकारादिक्षकारान्ता मातृपावरणी समाशान्ता च सावित्री गायत्री प्रणवाक्षरा शाकम्बरी वैष्णवी च सर्वदेव नमस्कृता नवदुर्गा विशालाक्षी करवीरनिवासिनी अब्जिका कौलिका शास्त्री वीणा पुस्तक धारिणी सर्वशक्तिस्त्रीशक्तिश्च ब्रह्म विष्णु शिवात्मिका इडा पिङ्गल मध्यस्था यज्ञसेना ध्रुवा दीक्षा दशिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्वीजा ध्यानगोचरा सर्वतीर्थस्थिता सिद्धा भूपर्वतनिवासिनी वेदशास्त्र ब्रह्मरूपा षडङ्गपद विक्रमा शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी व्रतिनी मौनिका देवी ब्रह्माणी ब्रह्मचारिणी एकाक्षर परा तारा तारका भयभञ्जनी ऋतंहरा निराधारा निराकाराधिकाक्षराकामा बस्या पौर्णमासी महाधुतिः सिनिवाली विशालाक्षी रक्षोज्ञष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी जया च विजया चैव जयन्ती च पराजिता युद्धावहा महादेवी सर्वभूतनिवासिनी अयुता युद्धरूपा च प्रशान्ता सर्वरूपिणी समुद्रवस निशानी ब्रह्माण्ड श्रोणि मेखला पञ्चवक्त्रा दश भुजा शुद्ध स्फटिक सन्निभा शारदाशाङ्करी धारा सर्व गंगा सरस्वती वेणी यमुना नर्मदा तथा रक्तापिता सिता शर्वा सर्ववर्णा निरेश्वरी गुर्वी कात्यायनी समसारा नवतारिणी कपिका कर्णिका शोणा मल्लिका नव मल्लिका कौशिकी चक्रिया देवी सबला चक्रिका सिता सर्वभक्त्यात्मिका पडितर्वी भक्तिर्विजयात्मिका दिग् वासा नववासा च कर्णिका कमलोद्भवा श्रीसुप्त लक्ष्णा देवी दुर्गा सुप्त प्रबोधिनी श्रद्धा मेधा धृति प्रज्ञा धारणा शान्तिरेव चा श्रुति स्मृतिर्धुतिर्धन्य वधिरेष्टा मनस्विनी विभक्ता वैष्णवी माया सर्व प्रभञ्जनी महेन्द्री मान पुष्टाङ्गी महेन्द्रा तालरूपिणी अवस्था त्रय निर्मुक्ता सर्वरोग विवर्जिता येषणात्रय निर्मुक्ता गुण विवर्जिता योग ज्ञानैकरं याच योग ज्ञानपरायणा त्रयी विश्वा विशोकाख्या वेदान्त भारती कमला भाषा पद्मा पद्मावती प्रिया गौतमी गोमती गौरी नर सप्रवाहिनी नारायणी प्रमाधारा जाह्नवी शङ्करात्मिका व्याघ्रचरम परिधाना नागयज्ञोपवीतिनि निर्मासा भस्म दीग्धागी ब्रह्मकालस्वरूपिणी विषयणा च विशालाक्षि छाया देवी सुरेश्वरी चित्रघण्टा सुनन्दाश्रीर्मालिनी मनुसम्भवा स्तम्भना स्तम्भिनी वीणा वारुणी कृति मोहिनी द्वेषिणि गोराह घोरारुणरूपिणी रुद्र एकादशिनी कल्याणी लाभकारिणी देवदूती महादूती स्वप्न दुर्गाष्ट भैरवी सूर्यचन्द्रार्धमात्राया ग्रह नक्षत्ररूपिणी बिन्दुनादत् कलातीता बिन्दुनादत्रलातिका दुर्जना दुर्जयाकारा कारा कला षोडश काशपी कमला देवी नाभिचक्रन्निवासिनी षडाधार स्थिता भुय्या देविका चक्ररूपिणी आदित्या शर्वरी शुभ्रा शुम्भसुरनिवर्हि त्रिशिंखा विशिखा शुभ्रा कर्म निर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा शुद्ध ब्रह्मात्मिका बला कृतब्रह्मा सुखाधारा सर्वचित्रस्वरूपिणी मृतसञ्जीविनी देवी, कामिनी कामवर्जिता निर्वाणभाग्यदा देवी कौसिका कौशिकी क्षमा अविद्या गुणिनी वेदा निर्गुणा खण्डिता सदा सौमिनी वेदवी जाख्या शबला चक्रधारिणी दण्डिनी मुण्डिनी व्याघ्री शङ्किनी सोमसम्मता सौत्रामिणि सदानन्दा पञ्चबाण प्रभञ्जनी बाणशोण सहस्राक्षि सहस्र भुजपादुका सन्ध्यावली त्रिसन्ध्याख्या ब्रह्माण्डमीति धारिणी राजिकारत्नमाला च कामधेनुर्गुरुक्रमा चिंतामणि रोषा देवी कर्णिका स्वर्णभूषणा अश्वस्था वारुणी सेना काशिकाम प्रभञ्जनी रूपाध्या कान्ता काम्यत्तरानना मंत्र ब्राह्मण विद्या च नादरूपा हविष्मती अथर्वणा श्रुषि शून्या कल्पना वर्जिता सती सत्यज्ञात्रि प्रभा मैत्री प्रकृति पार्वणा सती अवर्णा पञ्चवर्णा च सुवर्णा भुवनेश्वरी त्रैलोक्य मोहिनी विद्या सर्वधाराक्षरेश्वरी हिरण्यवर्णा हद्मि सर्वोपत्रवनाशिनी कैवल्यपदवी लेखा सूर्यमण्डल संस्थिता सोममण्डल मंदल मध्यस्था नक्षत्रम् मण्डले स्थिता वायुमण्डलमध्यस्था मध्यस्था व्योममण्डल संस्थिता सर्वसिद्धान्त मार्गस्था सर्वसंहारकारिणी चक्रिका चक्रमार्गस्था चक्रमार्ग कौलिकी वक्रकेशी च यक्षिणी षडि च पावनी सुलभा पौरुषि पुष्ठी सर्वसत्व अर्धनारेश्वरी देवी सर्व प्रदायिनी पार्वती पौरुषी विद्या सर्वोपनिषदा स्थिता त्रिकाल ज्ञानदा शान्ता नन्दिनी कमलासना रक्षा शान्ति प्रधा देवि गन्धर्वी गन्धवाहिनी अचिञ्जलक्षणा गोत्रा नाम जात्यादिवर्जिता सप्तमात्रा परिच्छिन्ना कैवल्यज्ञानदीपिका व्योमकेशखिला धारा पञ्चकोषविलक्षणा पञ्चकोशात्मिका देवी परब्रह्मात्मिका भुषम् जरा जया जयन्ती चा लोकमाता प्रसूतिका वाग्देवी भरणाकान्ता सर्वसामान्यसंस्थिता दृष्टाङ्गा चतुष्षष्ठी गणिका विद्यया चिन्ता कालिन्दी कर्षिणी श्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिका शोणा वाराही च घराघरा नारसिन्धि महो ग्रासा भक्तानां मृत्युनाशिनी अन्तर्बहि स्थिता लक्ष्मीर्जरामरण त्रम्बका च महामारी सोम अदितिर्देव माता च सुमित्रा च सुयोलिका अष्ट प्रकृतिरिष्टा चा विभ्रष्टा विकृति कृती दुर्भिक्षंसिनी देवी सीता सत्यस्वरूपिणी ख्यातिश्च भार्गवी देवी देवयाना तपस्विनी शाकम् हरि महाघोरा गरुडोपरि संस्थिता मन्त्रव्याकरणाकारा ज्योतिषशास्त्रस्वरूपिणी इडा पिङ्गल मध्यस्था सुमना नाडि भेदिनी कालचक्र प्रयुक्ता सा कालचक्र प्रवर्तिनी वैशारदी शारदी श्रेष्ठा वै वैनासकी वरा रोहा श्रेणी मौली च बरबरा जृम्बिणी जृम्बिणी जृम्बा गणिका मणिका परा शरभा चन्द्रिका नन्दा सर्व व्याधि प्रभेशजा देवकी देव, देव शङ्काशा बार करुणाकरा शाम्भवी सर्वसम्पन्ना सर्वपाप प्रभञ्जनी एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा अर्धमात्रा तथा सूक्ष्मा स्वसम्या च तथा परा एकवीरा विशेषाख्या षड्वर्गाथ मनस्विनी निष्कर्मा निष्कला लोका ध्याना कर्मात्मिका गुणा सुसान्द्रानन्द सन्दोहा रूपिणी वाणी सर्वलङ्कार सामवेद पदन्यासा सत्कृता सत्कृता बला षडर्क कर्कशाकारा सर्वतर्क विवर्जिता आदिवर्णा सुवर्णा भा तपः सत्पररूपिणी ब्रह्मण्या ब्रह्म सन्ताना वासभक्त्या जनेश्वरी पुराण न्यायमीमांसा धर्मशास्त्राङ्गमिश्रिता वेदा वेदवती सर्वा हंस विद्याधिदेवता विश्वेश्वरी जगद्धात्री जगन्निर्माणकारिणी नारायणी महादेवी सर्वसत्त्वप्रवर्तिनी हिरण्याबाहुरूपासा हिरण्यपद सम्भवा कैवल्यपद विपुण्य कैवल्यपद गोचरा ब्रह्म भरणावरणा धारा सर्वलोक प्रवर्तिका सर्वदोषप्रभञ्जनी परायुक्ता सर्व पाशाङ्गकुशधरा देवी वेणी वादाक्ष कपालिनी महादंश्रा भ्रुकुटी कुटिधानना एकमूर्तिस्त्रयी धारा मधुकैटभञ्जनी सर्वा वासा सुवस्त्रा च बृहती जगती समा छन्दस्तिष्ठु प्रतिष्ठा च कल्याणी रक्षणात्मिका चक्षुष्मती महाघोरा खड्ग चर्म धरासिनी छन्दस्तिष्ठु प्रतिष्ठांका कलमासि करुणात्मिका शिल्पविद्याश्रया देवी सर्वतो भद्रकारिणी अचिन्त्य लक्षणा सिद्धा सुन्द्र भाष नितम्बिनी सर्वविद्यार्थ सम्पत्ति सर्वशास्त्रार्थ मातृका अकरा दीक्षकारान्ता मातृपाचलिपि क्रिया स्वाहा स्वधा स्वरूपा च स्तोत्राक्षर विभूषिता त्रयि विद्या सदा नन्दा त्रयि विद्या सदा शिवा सर्वज्ञा सर्वसाक्षी च प्रसन्ना चराचर अणिमादि गुणोपेता पराकाष्ठा परा गतिम् हंसयुक्त विमानस्था हंसारूढा शशिप्रभा भावना वासना वित्ति प्रकृति कमलामना तन्त्री तंत्रि प्राणि व्योम गङ्गा बलित्रिया वारुणी वरुणा वेषा रुद्रजुग् वामरूपिणी महानन्द नदी पुण्य गङ्गा पुण्याङ्गनाश्रया समाधिर्वारणा ध्येया श्रोतव्या श्रोत्रियागृणी राम प्रिया महादेवी सुपसद्रा भुजारुणा निपातारुन्धती जङ्गा सर्वमाता विशेषणी आसिना च शयाना च तिष्ठन्ति धावतीति च लक्ष्मीलक्ष्मीरूपा च स्वरूपा गणिका कृतिः एकरूपा तपोरूपा स्वरूपा च तथा कृतिः स्वराकारा निराकारा महाकाली महाकन्या सरस्वती महासरस्वती देवी भक्तानु